चतुर्भुज जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो वेदगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथ लोकनाथ नीलाद्रिसः परहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणिः चक्रपाणिः पद्मनाभ नरोत्तमः जगतां पालकव्यापी सर्वव्यापी सुरेश्वरः लोकराज देवराजः शक्रभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः ताख्याध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्र वासुदेव माधव मधुसूदनः दैतारिः पुण्डरीकाक्ष वनमाली बलप्रियः ब्रह्मा विष्णुः वृषिवंश मुरारिः कृष्णकेशवः श्रीरामः सच्चिदानन्द गोविन्दः परमेश्वरः विष्णुर्विष्णुर्महाविष्णुर्भवविष्णुर्महेश्वरः लोककर्ता जगन्नाथ लोककर्ता जगन्नाथ महाकर्ता महजसाः महर्षि कपिलाचार्य लोकचारी सुरहरिः आत्मा च जीवपालश्च सुरः संसारपालकः एकनेक मम प्रिय ब्रह्मवादी महेश्वरः दिव्युजश्च चतुर्बाहु शतबाहु सहस्रकः पद्मपत्र विशालाख्यः पद्मगर्भ परहरिः पद्महस्त देवपाल दैतारी दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्नारणसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्त गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्ववेदप्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गर्पलब्धिश्च तुलसीप्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः। जय जगन्नाथ जय सीताराम। एतिके रोची म्यूजिक नाई बोली गीतटा टी अबागिया तुमको लगुव शुणा कि स्वर मोर ठीक अच्छे। जय जगन्नाथ सीताराम जय सीताराम।